लीलाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति चणैर्वण्णैर्महर्षिभिरहर्षिदं तौष्टूयमानोऽस्मि यदा वयं गतवर्गे वयं यद् दृष्टवन्तः अस्माकं सूत्रं चलति स्म उदीचां माङो व्यतिहारे इति सूत्रं चलति स्म। उदीचां माङो व्यतिहारे इति सूत्रस्य विवरणमपि मया कृतं। तत्र व्यतिहारे अर्थे उदीचां माङः व्यतिहारे इति उक्तं। तत्र व्यतिहारे इति तत्र विनिमयः इति उक्तमर्थः। व्यतिहारः अर्थः यत्र भवति तत्र माङ् धातोः त्वाप्रत्ययः भवति इति तत्र अस्माभिः चर्चितं। तदनन्तरं पुनः तत्र अपूर्वकालार्थमिदम् इत्यपि तत्र विवरणं प्रदत्तम्। अपूर्वकालार्थमिदं तदपि मया विवृतं। तर्हि एवं तत्र अस्ति मेङ् प्रणिधाने इति धातुः अस्ति। तत्र मेङ् प्रणिधाने इति धातोः विषयः एषः। तत्र मेङ् इति धातुः अस्ति। तत्र ङकारः इत् भवति। तत्र एका परिभाषा अस्ति अनुबन्धकृतम् एजन्तत्वं नास्ति इति। तत्र मेङ् इति अन्ते ङकारः भवति। तर्हि अयं धातुः एजन्तव वा न वा इति चर्चा अस्ति एकत्र परिभाष्यन्तुशेखरे। मेङ् इति अस्ति खलु, मेङ् इति भवति चेत् एजन्तत्वम् अस्ति वा न वा इति विषयः अस्ति। तर्हि तत्र आचार्यः तत्र कथयति अनुबन्धद्वारा एजन्तत्वं न भवति इति उक्तम्। अनुबन्धलोपानन्तरमेव धातोः एजन्तत्वम् अस्ति वा इति। तर्हि अत्र मे इति अस्ति। तर्हि एजन्तधातुः अस्ति अनुबन्धलोपानन्तरं। तदेव न अनुबन्धकृतम् अनेजन्तत्वम् इति एका परिभाषा अस्ति। कारण अन्यथा आदेश उपदेशे अशिति इति सूत्रस्य प्रवृत्तिः न भवति। यदि धातु एजन्तधातु अस्ति चेत् एकारस्य स्थाने आकारादेशः भवति। मे इत्यस्य स्थाने किं भवति? आकारादेशे मा इति भवति। परन्तु धातु यदि ङकारमपि स्वीकृत्य पश्यति चेत् तत्र एजन्तत्वं नास्ति। तस्य अन्तिमवर्णः अस्ति ङकारः। तर्हि एच् इति अन्ते नास्ति, ङकारः अन्ते अस्ति। तर्हि तत्र आदेश उपदेशे अशिति इति सूत्रस्य प्रवृत्तिः भवति वा न वा इति विषयः। तर्हि तत्र आचार्यः कथयति न अनुबन्धकृतम् अनेजन्तत्वम्, अर्थात् अनुबन्धेन एजन्तत्वं नास्ति इति वक्तुं न शक्यते। अनुबन्धः अस्ति इति कृत्वा तत्र एजन्तत्वं नास्ति इति न, तद्भवत्येव। तस्य कृते इदं सूत्रं तत्र ज्ञापकरूपेण दत्तमस्ति परिभाष्यन्तुशेखरे। उदीचां माङः व्यतिहारे इति सूत्रं तत्र ज्ञापकमस्ति एतस्य। अर्थात् आचार्यः स्वयमेव तत्र मेङ् धातोः प्रयोगः माङः इति कृतमस्ति। अर्थात् तत्र अनुबन्धकृतम् एजन्तत्व अनेजन्तत्वं नास्ति। अर्थात् धातुम् एजन्तमित्येव गणयामः इत्यर्थः। धातुम् एजन्तमित्येव गणयामः। तेन कारणेन तत्र मा इति आचार्यस्य प्रयोगः। अत्र पश्यतु, मेङ् इति धातुः अस्ति, परन्तु आचार्यः माङः इति प्रयोगं कृतवान् अस्ति। तस्य आशयः एवमस्ति, अनुबन्धकृतम् अनेजन्तत्वं न अनुबन्धकृतम् अनेजन्तत्वम् इति एका परिभाषा ततः भवति। धातोः यदा एजन्तत्वं यदा पश्यति तत्र अनुबन्धलोपानन्तरमेव द्रष्टव्यम् इत्यर्थः। अनुबन्धसहितस्य नास्ति इति तस्य आशयः कथनस्य। तस्मिन् विषये तावदेव तस्य सूत्रस्य विषये वक्तव्यमस्ति। अन्य सर्वविवरणं मया ह्यः तु कृतमस्ति। तस्मात् इदानीं पुनः विवरणस्य आवश्यकता तत्र नास्ति। तदनन्तरं वयम् अग्रे गच्छामः। तत्र
अग्रिमं सूत्रमस्ति मयतेरिदमन्यतरस्याम् इति अग्रिमं सूत्रम्। मयतेरिदमन्यतरस्याम् इति अग्रिमं सूत्रमस्ति। तस्य सूत्रस्य विवरणं पश्यामः। मयतेः इति षष्ट्यन्तमस्ति। मयतेरिति षष्ठी, मयतेः अनन्तरं तत्र इद मयतेः इति एकमस्ति, इत् इति अस्ति द्वितीयं पदं, तृतीयं पदमस्ति अन्यतरस्याम् इति त्रिपदं सूत्रम्। मयतेः इत् अन्यतरस्याम् इति तत्र मयतेः इत्युक्ते मेङ् धातोः इत्यर्थः, धातुनिर्देशः अस्ति। मयतेः इति मेङ् धातोः, मयतेः इकारादेशो वा भवति ल्यपि परतः इति उक्तम्। ल्यप् प्रत्यये परे, ल्यप् प्रत्यये परे किं भवति वयं जानीमः। तत्र ल्यप् प्रत्ययः भवति यत्र तस्मिन् सन्दर्भे इति अर्थे समासे अनन्यपूर्वे त्वः ल्यप् इति ल्यप् विधायकं सूत्रमस्ति। तदग्रे वयं पठामः, तत् सूत्रम् अग्रे आगमिष्यति। समासे अनन्यपूर्वे त्वः ल्यप् इति यत्र ल्यप् प्रत्ययः भवति तत्र इत्यर्थः ल्यपि। मयतेः इकारादेशः भवति इति उक्तं। मेङ् धातोः विकल्पेन अन्यतरस्याम् इति अस्ति, ल्यपि इति अनुवर्तते। सूत्रे ल्यप् इति नास्ति, भवन्तः अत्र न ल्यपि इति सूत्रात् ल्यपि इति तत्र अनुवर्तते, ल्यपि इति अनुवर्तते, ल्यप् प्रत्यये परे इत्यर्थः। अर्थात् मेङ् धातोः विकल्पेन इकारादेशः भवति ल्यप् परे इति सूत्रस्य अर्थः। ल्यप् परे इति अस्ति। आनुषङ्गिकं सूत्रम्, इदं सूत्रम् एतस्य प्रकरणस्य नास्ति। इदं सूत्रं षष्ठाध्यायस्य चतुर्थपादस्य सूत्रमस्ति। षष्ठाध्यायस्य चतुर्थपादस्य इदं सूत्रम् आनुषङ्गिकं सूत्रं सन्दर्भवशात् अत्र आचार्यः प्रक्रियादृष्ट्या अत्र प्रतिपादितवान् अस्ति। तावदेव एतस्य सूत्रस्य विवरणं कर्तव्यमस्ति। तदा वयम् अग्रे गन्तुं शक्नुमः एतस्य उदाहरणं प्रति। अत्रापि सिद्धान्तकौमुद्याम् एवमस्ति, मेङः इकारः अन्तादेशः स्यात् वा ल्यपि विकल्पेन इत्यर्थः। अत्रापि वयं पश्यामः एकवारं बालमनोरमायां किमस्ति इति। बालमनोरमायां तावदन्यत् किमपि नास्ति। मयतेरिदमन्यतरस्याम् इति ल्यपि इत्यतः वा अन्यस्य संयोगादे इत्यतः वा इति न ल्यपिति इति ल्यपि इति च अनुवर्तते इत्येव अस्ति। तत्र एवमस्ति, अपमित्य याचते इति एकः प्रयोगः। अपमित्य याचते, अपमित्य याचते इति, अपमित्य इति एकः शब्दः। तस्य अर्थः एवमस्ति, तस्य अपमित्य याचते इत्युक्ते तस्य अर्थः अत्र दत्तः अस्ति। किञ्चित् इण्ट्रेस्टिङ्ग् अस्ति। त्वया गौः दत्ता चेत् मया महिषी दीयते इत्येवं विनिमयं कर्तुं गां याचते इत्यर्थः। पश्यतु, तस्य शब्दस्य अर्थः, भावार्थः एवमस्ति। त्वया अपमित्य याचते, कमपि वस्तुविशेषं, त्वया गौः दत्ता चेत् मया महिषी दीयते इत्येवं विनिमयः। एकः अपरं वदति, तर्हि तस्मिन् अर्थे विनिमयं कर्तुं गां याचते, तदेव अपमित्य याचते इति। अन्यस्य हस्ते गौः अस्ति, एकस्य हस्ते महिषी अस्ति, तर्हि यः गोस्वामी किं वदति, अहं गां ददामि, भवान् मह्यं महिषीं ददातु इति। तादृशी याचना अपमित्य याचते, याचते इत्यर्थः। अपमित्य इत्यस्य एवम् अर्थः। पश्यतु कियत् सूक्ष्मं भावमपि प्रतिपादयितुं एतादृशाः शब्दाः भाषायां सन्ति। सामान्यतः वयं न जानीमः। यदि वयं जानीमः चेदपि एतस्य प्रयोगं कुर्मः चेत् जनाः अवगन्तुमपि न शक्नुवन्ति। तर्हि एतादृशशब्दानां प्रचारः करणीयः। अपमित्य याचते इति अस्ति। कथं प्रक्रिया भवति इति वयं पश्यामः। अपमित्य याचते इत्यत्र अप इति अस्ति, अप इति अस्ति। तदनन्तरं मा मेङ् धातु, मेङ् धातु अस्ति। मेङ् धातोः
तत्र किं भवति मेङ् धातु आदेश उपदेशे अशिति इति मा इति भवति मा इति भवति तत्र तदनन्तरं पुनः उदीचां माङः व्यतिहारे इति सूत्रेण तत्र त्वा भवति पूर्वसूत्रेण त्वा इति भवति त्वा त्वा भवति चेत् ततः तत्र किम् अवशिष्यते त्वा इति अवशिष्यते तर्हि अप मा त्वा इति अवशिष्यते अप मा अनन्तरं त्वा इति अवशिष्यते पश्यतु एवं स्थिते अप मा त्वा इति स्थिते तत्र एवं भवति त्वा इति इदानीम् उपसर्गः अस्ति तत्र अप इति उपसर्गपूर्वक मा धातु त्वा भवति समासे अनञ् पूर्वे त्वो ल्यप् समासे अनञ् पूर्वे त्वो ल्यप् त्वः स्थाने ल्यप् भवति ल्यप् भवति चेत् तत्र ल्यप् आदेशः भवति अप मा ल्यप् एवं भवति ल्यप् भवति पश्यतु तत्र पुनः तत्र अनुबन्धलोपे अप मा य इति भवति अप मा य इति भवति अप मा य इति स्थिते इदानीम् अनेन सूत्रेण विकल्पेन इकारादेशः भवति मयतेरन्यतरस्याम् इति सूत्रेण तत्र किं भवति विकल्पेन मा इत्यस्य आकारस्य स्थाने इकारादेशः भवति इकारादेशः भवति चेत् अप मि अनन्तरं य इति भवति वयं जानीमः ल्यप् अस्ति पित्त् अस्ति पित्त् अस्ति तत् पित्त् अस्ति इति कृत्वा ह्रस्वस्य पिति कृति तुक् इति सूत्रेण तत्र तुकागमः भवति चेत् अप मि त य इति भवति मिलित्वा अपमित्य इति भवति अपमित्य इति भवति तस्मात् सुप्रत्ययः भवति परन्तु ल्यप् इत्यादीनां किं भवति तत्र त्वा तो सुन् कसुनः इति अव्ययसंज्ञा भवति त्वा अस्ति खलु त्वा तो सुन् कसुनः इति अव्ययसंज्ञा भवति चेत् अव्ययाद् आप्सुपः इति सूत्रेण सुप् प्रत्ययस्य लोपः तर्हि अपमित्य इति सिद्धरूपं भवति इति एतस्य सिद्धरूपं भवति अपमित्य इति शब्दः एवं तस्य शब्दस्य व्युत्पत्तिः भवति राइट एवं तत्र अस्ति यदि तत्र विकल्पेन इकारादेशः नास्ति तर्हि कथं भवति इकारादेशः वैकल्पिकः इकारादेशः नास्ति चेत् अप अनन्तरं मा अनन्तरं य इति भवति अप मा य अत्र ह्रस्वः नास्ति इति कृत्वा अपमा इति अस्ति तत्र किं भवति अपमाय इत्येव भवति इति रूपद्वयं भवति अपमाय इति भवति तत्र अपमाय इति एकं रूपं भवति अपमित्य इति अपरं रूपं भवति इति तत्र एतत् पश्यतु भवन्तः अपमित्य याचते इत्यपि प्रयोगः अस्ति अपमाय इत्यपि प्रयोगः अस्ति उदीचां ग्रहणात् यथा प्राप्तमपि याचित्वा अपमति तत्र सूत्रे उदीचां माङः व्यतिहारे इति सूत्रे उदीचाम् इति प्रयोगः अस्ति उदीचाम् इति प्रयोगः अस्ति इति कृत्वा यथा प्राप्तम् इत्युक्ते समानकर्तृकयोः पूर्वकाले इति पूर्वकालिकक्रियायां त्वा प्रत्ययः अपि भवति इत्यर्थः याच धातोः त्वा प्रत्ययः भूत्वा याचित्वा अपमयते इत्यपि प्रयोगः भवति समानकर्तृकयोः पूर्वकाले इति सूत्रं वयम् इदानीं पठामः अग्रे तद् इदानीम् एकं द्वयं सूत्रानन्तरं तत् सूत्रम् अत्र दृश्यते तस्मिन् सन्दर्भे वयम् एतत् पश्यामः तस्मिन् अर्थे त्वा प्रत्ययः तु भवत्येव यदा समानकर्तृकयोः पूर्वकाले इति यथा प्राप्तं तत् सामान्यस्वरूपेण तत्र भवति तत्तु भवत्येव तदेव तत्र दर्शितं याचित्वा अपमयते इत्यपि प्रयोगः अस्ति अपमित्य याचते इत्यपि प्रयोगः अस्ति इति आचार्यः तत्र यथा प्राप्तमपि इति
तद् दर्शयितुमेव उदीचां ग्रहणं कृतमत्र इति अस्ति। उदीचां ग्रहणं तदर्थम्, अर्थात् सूत्रे तत्र उदीचाम् इति शब्दस्य ग्रहणेन तत्र एषः अर्थः सिद्ध्यति इत्यर्थः। इति तावदस्ति तस्य विवरणं, तावदेव एतस्य सूत्रस्य विवरणमस्ति। अग्रिमं सूत्रमस्ति परावरयोगे। परावरयोगे इति अस्ति, परावरयोगे च इति सूत्रं। परावरयोगे इति परेण पूर्वस्य अवरेण परस्य योगे गम्ये धातोः त्वा इति प्रत्ययः भवति इति उक्तम्। परेण पूर्वस्य, यदि पूर्वं परं किमपि वस्तुविशेषः अस्ति तस्य तेन पूर्वेण सह परेण पूर्वस्य सम्बन्धः, अथवा अवरेण पूर्वं यदस्ति तेन परस्य योगः गम्ये धातोः त्वा प्रत्ययः भवति इति अस्य एकः विशिष्टः प्रयोगः, वैशिष्ट्यपूर्णः प्रयोगः, भाषायाः वैशिष्ट्यमेतत्। परस्य पूर्वेण योगे, अवरस्य पूर्वस्य परेण योगे गम्ये परधातोः धातोः किं भवति, त्वा प्रत्ययः भवति इत्यर्थः। तदर्थात् अवगन्तुं वयं प्रयत्नं कुर्मः। तत्र एवमस्ति, यदा पश्यतु अप्राप्य नदीं पर्वतः इति एकम् उदाहरणं, तस्मात् उदाहरणात् वयं पश्यामः। अप्राप्य नदीं पर्वतः इति अस्ति एतस्य। इदानीं वयं प्रकरणम् अनुसरामः, तत्र तृतीयाध्यायमेव वयम् आगतवन्तः। पश्यतु, विवरणम् एतत् अधिकं न, त्वा इति अनुवर्तते, कृत् इति अनुवर्तते। परावराभ्यां योगः परावरयोगः, परेण पूर्वस्य योगे गम्यमाने, अवरेण च परस्य अवरेण च परस्य योगे गम्यमाने धातोः त्वा प्रत्ययः भवति इति। यदा परेण गम्यमाने इत्यस्य उदाहरणं, परेण पूर्वस्य योगे इत्यस्य उदाहरणमस्ति। परेण तावत् अप्राप्य नदीं पर्वतः स्थितः। तत्र एवमस्ति, अप्राप्य नदीं पर्वतः इति एकः प्रयोगः। अप्राप्य नदीं पर्वतः स्थितः, तत्र किमस्ति, तस्य आशयः एवमस्ति, परनदीयोगः अत्र पर्वतस्य इत्युक्ते परभागे काचित् नदी, पूर्वभागे पर्वतः इत्यर्थः तस्य। तत्र अत्र आशयः एवमस्ति, नदी अनन्तरं पर्वतः पूर्वम् इति अर्थस्य प्रतीतिः भवति अस्माद्। अस्माद् कस्य अर्थस्य प्रतीतिः भवति, पूर्वं तत्र पर्वतः, तदनन्तरं नदी इत्यर्थः तत्र गम्यमानः अस्ति। तदेव तस्य अप्राप्य नदीं पर्वतः इति। परनदीयोगः अत्र पर्वतस्य इत्युक्ते पर्वतः प्रथमः, तदनन्तरं नदी इत्यर्थः गम्यते। अत्र अप्राप्य नदीं पर्वतः इति विशिष्टः प्रयोगः। एतद् वयं भाषायाः अत्रैव समस्या भवति, व्याकरणपठने समस्या कुत्र भवति इत्युक्ते, वयं प्रयोगान् न जानीमः, वयं भाषायां प्रयोगं न जानीमः, प्रयोगम् अज्ञात्वा व्याकरणं पठति इत्यत्र समस्या भवति। कारणं तत्र कश्चन अर्थः अस्ति, सः अर्थः अस्माकं मनसि न तिष्ठति। यदि अर्थं वयं जानीमः तर्हि तस्य व्याकरणम् अवगन्तुं सरलं भवति। कारणम् अयं प्रयोगः एव नूतनः प्रयोगः अस्माकं कृते। तेन कारणेन तद् मनसि तद् कियद् आगच्छति इति अहं न जानामि। सा एषा समस्या तु व्याकरणाध्ययनकाले तु भवत्येव। कारणं प्रथमं भाषाध्ययनं करणीयं, तेन सह व्याकरणस्य अध्ययनं करणीयं। केवलं व्याकरणस्य अध्ययनं भवति चेत् किञ्चित् एतादृशप्रयोगेषु कष्टं भवति। अप्राप्य नदीं पर्वतः इति प्रयोगः, तर्हि तस्य आशयः परनदीयोगः अत्र पर्वतस्य। पश्यतु, तस्य विपरीतम्, अतिक्रम्य पर्वतं स्थिता नदी, अतिक्रम्य पर्वतं स्थिता नदी। तत्र किमस्ति, प्रथमं तत्र तस्मिन् उदाहरणे किमस्ति, तत्र प्रथमं नदी, प्रथमं तत्र कः अर्थः, अतिक्रम्य पर्वतं स्थितः इति भवति।
तत्र अवर शब्दस्य परेण सह योगः अत्र उदाहरणम्। नदी तत्र अनन्तरं पर्वतः पूर्वम् इति तत्र अवरपर्वतयोगः अत्र नद्याः। अवरपर्वतयोगः अत्र नद्याः। अवरपर्वतयोगः अत्र नद्याः इति तस्य आशयः। इत्युक्ते तत्र नदी अनन्तरं पर्वतः पूर्वम् इति तत्र अर्थः भवति। अर्थः समानः, परन्तु प्रयोगे किञ्चित् भेदः अस्ति। अप्राप्य नदीं पर्वतः परनदीयोगः अत्र पर्वतस्य, अतिक्रम्य पर्वतं स्थिता नदी इत्युक्ते अवरपर्वतयोगः अत्र नद्याः। अर्थात् नद्याः पर्वतेन सह योगः अत्र दर्शयति। प्रथमं पर्वतस्य नद्या सह योगं दर्शयति। नदी पर्वतं च समानस्थाने एव भवति, तत्र भेदः नास्ति, परन्तु भाषायाः तत्र उपस्थापने अर्थोपस्थापने कश्चन भेदः विशिष्टता अस्ति इत्यत्र। तर्हि पश्यतु, अप्राप्य नदीं पर्वतः इत्यत्र किं भवति? तत्र नञ्पूर्वक तत्र एवमस्ति, प्राप्य अप्राप्य इति अस्ति। अप्राप्य इत्यत्र पश्यतु, नञ्पूर्वक नञ् आ, अनन्तरं प्राप् प्राप् प्रा उपसर्गपूर्वक अप् आप, तर्हि प्राप् इति भवति। प्राप् अनन्तरं तस्मात् वा त्वप्रत्ययः अनेन सूत्रेण त्वा प्रत्ययः भवति। तर्हि तत्र आ प्राप् त्वा इति भवति। तर्हि तत्र त्वा इत्यस्य स्थाने किं भवति? प्राप् अनन्तरं त्वा इत्यस्य स्थाने ल्यप् इत्युक्ते या। तर्हि अप्राप्य इति तत्र रूपं भवति। ल्यप् भवति चेत् अप्राप्य इति तत्र रूपनिष्पत्ति। अनन्तरं सुप्रत्ययस्य लोपः भवति अव्ययाद् आप्सुपः इति सूत्रेण, तस्मात् अप्राप्य इति भवति। तदि एकमस्ति। तदनन्तरम् अतिक्रम्य इत्यत्रापि एवमेवं करणीयं। क्रमुपादविक्षेपे इति धातुः अस्ति। अतिक्रम्य, अति उपसर्गपूर्वक क्रम धातु, अति उपसर्गपूर्वक क्रम धातोः तत्र ल्यप् त्वा भवति। त्वा इत्यस्य स्थाने ल्यप् आदेशः। तर्हि अत्र एवं भवति, अतिक्रम्य इति प्रयोगः भवति। अतिक्रम्य इति प्रयोगः भवति। एवं प्रयोगद्वयं तत्र दर्शितमस्ति। एवं तत्र अप्राप्य अनन्तरम् अतिक्रम्य इति प्रयोगद्वयं। परनदीयोगः अत्र पर्वतस्य, अतिक्रम्य पर्वतं स्थिता नदी, अवरपर्वतयोगः अत्र नद्याः इति। द्वयोः भेदः एवमस्ति, भावभेदः अस्ति प्रयोगे। प्रयोगस्य कश्चन भावः अस्ति खलु, तत्र भेदः अस्ति, अन्यत् किमपि नास्ति। कारणं प्रथमं तु अप्राप्य नदीं पर्वतः इति, तर्हि परनदीयोगः अत्र पर्वतस्य परनदीयोगं दर्शयति। अपरत्र अतिक्रम्य पर्वतं स्थिता नदी इत्यत्र पूर्वपर्वतस्य नद्या सह योगः तत्र दर्शयति इत्यर्थः। अवरपर्वतयोगः अत्र नद्याः। प्रथमं पर्वतस्य परनदीयोगः, द्वितीये नद्याः अवरपर्वतयोगः इति भेदः, तत्र अर्थे भेदः इति अस्ति। एतावत् तस्य उदाहरणस्य विवरणमस्ति। एतावदेव तस्य अस्ति। अग्रे गच्छामः वयम्। अग्रिमं सूत्रं तु बहु प्रसिद्धं सूत्रमस्ति। किं? समानकर्तृकयोः पूर्वकाले इति त्वाप्रत्ययविधायकं सूत्रं। त्वाप्रत्ययविधायकं सूत्रं प्रसिद्धं सूत्रमस्ति। समानकर्तृकयोः पूर्वकाले इति तत्र सूत्रमस्ति। पश्यतु, समानकर्तृकयोः इति सप्तमी द्विवचनं। समानः कर्ता,
ययोः तौ समानकर्तृकौ समानः कर्ता ययोः तौ समानकर्तृकौ तयोः इति समानकर्तृकयोः इति अस्ति। पूर्वकाले इति शब्दः पूर्वश्च असौ कालः पूर्वकालः तस्मिन् पूर्वकाले इति अस्ति। इति शब्दद्वयं समानकर्तृकयोः पूर्वकाले इति पूर्वश्च असौ कालः पूर्वकालः तस्मिन् इति पूर्वकाले इति तस्य विवरणमस्ति। विग्रहवाक्यमेवमस्ति। तर्हि समानकर्तृकयोः पूर्वकाले इति द्विपदं सूत्रं त्वा इति अनुवर्तते। त्वा इति अनुवर्तते अलं खल्वोः प्रतिषेधयोः प्राचां त्वा इति सूत्रात् ह्यः वयं दृष्टवन्तः इदं सूत्रम् अलं खल्वोः इति तस्मात् त्वा इति अनुवर्तते कृत् इति भवति अन्यत् सर्वं यथापूर्वं भवति। पश्यतु एकस्मिन् वाक्ये समानः कर्ता ययोः धात्वर्थयोः तत्र पूर्वकाले धात्वर्थे वर्तमानात् धातोः त्वा प्रत्ययः भवति। पश्यतु एकं वाक्यं तत्र एकः कर्ता तत्र क्रियापदद्वयं भवति। तर्हि तत्र एका उभयक्रिया समानसमये तु न भवति पूर्वापरिभावः तु भवत्येव। तत्र पूर्वक्रियार्थकधातोः किं भवति त्वा प्रत्ययः भवति। यदा उदाहरणाय वयं पश्यामः यदा एवमस्ति यदा रामः भुक्त्वा व्रजति तत्र धातुद्वयमस्ति भुजधातुः अपि अस्ति व्रजधातुः अपि अस्ति। भुजधातुः अपि अस्ति व्रजधातुः अपि अस्ति। व्रजति इति अस्ति भ्रमणं करोति। तर्हि कदानन्तरं भुक्त्वा भोजन उत्तरं तर्हि पूर्वकालक्रिया भोजनं तदनन्तरम् उत्तरकालक्रिया व्रजति। तर्हि पूर्वकालक्रियार्थवृत्तेः धातोः तत्र किं भवति त्वा प्रत्ययः भवति। तस्मात् भुक्त्वा व्रजति इति प्रयोगः भवति। पीत्वा व्रजति इति अत्र उदाहरणमस्ति। तत्र एवमस्ति अर्थात् भुजधातुः अपि अस्ति व्रजधातुः अपि अस्ति भुजधातुः अपि अस्ति व्रजधातुः अपि अस्ति। तत्र रामः एव भोजनम् अपि करोति रामः एव व्रजति उभयमपि अस्ति। तत्र रामः एव कार्यक्रियाद्वयस्यापि कर्ता रामः। तर्हि तत्र किं भवति यदा गमनक्रियापि रामस्य भोजनक्रियापि रामस्य अर्थात् उभयोरपि धातोः कर्ता रामः। तर्हि तत्र प्रथमम् एका क्रिया भवति अनन्तरम् अपरा क्रिया भवति। अत्र विवक्षा प्रथमं भोजनं तदनन्तरं व्रजनम् इति अस्ति। विवक्षायाम् एवमस्ति। तर्हि प्रथमं भोजनं तर्हि पूर्वकालक्रिया नाम भोजनं भुजधातु तर्हि तस्मात् त्वा प्रत्ययः भवति। तस्मादेव भुक्त्वा व्रजति इति प्रयोगः भवति। भुक्त्वा व्रजति इति प्रयोगः भवति। पश्यतु अत्र समानकर्तृकयोः धात्वर्थयोः पूर्वकाले विद्यमानात् धातोः त्वा स्यात्। एतत् प्रसिद्धं भवन्तः सर्वे जानन्ति एव। समानकर्तृकयोः धात्वर्थयोः पूर्वकाले विद्यमानात् धातोः त्वा स्यात् इति अस्ति। यदा पश्यतु उदाहरणं भुक्त्वा व्रजति इति अस्ति। तत्र समानकर्तृकयोः क्रिययोः धातोः इत्यत्र द्वित्वम् अतन्त्रम्। अत्र द्वयोरपि केवलम् अस्मिन् वाक्ये द्वौ एव क्रियाशब्दौ भवतः इति नास्ति। तदेव द्वित्वम् अतन्त्रम् इति उक्तम्। द्वित्वम् इति तत्र संख्यायाः विवक्षा नास्ति। अर्थात् तत्र भुक्त्वा तत्र इतोपि स्नात्वा भुक्त्वा पीत्वा व्रजति इत्यपि कर्तुं शक्यते। कारण तत्र एवं नास्ति केवलं भुक्त्वा व्रजति इति द्वयोरेव धातोः प्रयोगः करणीयः इति तत्र द्वयम् इति समानकर्तृकयोः इति दर्शनेन तथा द्विवचनं द्वयोः इति द्वित्वम् एव द्वयोः क्रिययोः इति नास्ति। तदेव तत्र उक्तं द्वित्वम् अतन्त्रम्। अर्थात् द्वित्वस्य विवक्षा नास्ति। अनेकक्रियाः अपि भवितुमर्हन्ति।
अनेकक्रियाः अपि भवन्ति। यदा उदाहरणाय यदि वयं तत्र यदा यदा अन्य क्रियापदानि स्नात्वा भुक्त्वा पीत्वा व्रजति इति तत्र पश्यतु, यदा अत्र अस्ति एव पश्यतु, स्नात्वा भुक्त्वा पीत्वा व्रजति इत्यपि प्रयोगः भवति इति तावदेव तस्य विवरणं तावत्पर्यन्तम् उक्तं। तत्र प्रक्रिया तु सरला अस्ति। तत्र वयम् एकं पश्यामः चेत् यदा प्रथममस्ति भुज धातुः अस्ति, भुज धातोः भवति चेत् किं भवति, यदा यदा भुज इति धातुः अस्ति, भुज इति धातोः तत्र किं भवति, त्वा प्रत्ययः भवति चेत् एवं भवति, त्वा इति भवति। तर्हि भुज इति ज इत्यस्य स्थाने चोः कुः इति कुत्वं भवति। तर्हि किं भवति, कुत्वं भवति चेत् भुग इति त्वा इति भवति। अनन्तरं तत्र चोः चर्त्वं भवति चेत् तत्र भुक्त्वा इति भवति। भवन्तः जानन्ति एतस्य अव्ययसंज्ञा अस्ति, त्वातो सुन् कसुनः इति अव्ययसंज्ञा भवति। अव्ययसंज्ञा भवति इति कृत्वा तस्य सुप्रत्ययः भवति चेदपि अव्ययादाप्सुभः इति सूत्रेण तस्य सुप्रत्ययस्य लोपः भवति। तर्हि भुक्त्वा इत्येव तत्र रूपं भवति, भुक्त्वा इति रूपं भवति। भुक्त्वा इति भवति। एवम् अन्य उदाहरणानि अपि द्रष्टव्यानि। यदा यदा तत्र स्नात्वा वा भवतु, स्नाधातु स्नात्वा भवति, भुक्त्वा भवति, पाधातु अस्ति चेत् पीत्वा इति भवति। एवं तत्र सन्दर्भानुसारं तत्र अवगन्तव्यम् इत्यर्थः। तत्र पुनः आचार्यः एकं सूत्रं तत्र स्मारयति अस्मान्। किं सूत्रं स्मारयति, अनुदात्त इति तत्र दत्तमस्ति। अनुदात्त पश्यतु, एतत् पश्यतु, अनुदात्तोपदेश इति सूत्रमस्ति, शृणुमः। अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिकलोपोच्छलिक्निति। इदं सूत्रम् अस्माभिः द्वित्रिवारं चर्चितमस्ति। अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिकलोपोच्छलिक्निति। अनुनासिकलोपविधायकसूत्रस्य स्मरणं कारयति आचार्यः अत्र। अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिकलोपो झलि किङिति इति। कित् ङित् प्रत्यये परे अथवा झलादि प्रत्यये परे किं भवति, अनुनासिकस्य लोपः भवति। ये धातवः अनुनासिकान्ताः अनुदात्तोपदेशाः सन्ति तेषाम् अङ्कस्य वन इत्यस्य अङ्कस्य तथा तनोति इत्यादीनाम् अङ्कस्य झलादि कित् कित् प्रत्यये परे अनुनासिकस्य लोपः भवति इति आचार्यः तत्र दर्शयति। कारणं तत्र त्वान्तस्य एकम् उदाहरणं तत्र पश्यतु। विष्णुं नत्वा स्तौति इति उदाहरणं तत्र दत्तमस्ति। विष्णुं नत्वा, एतत् सर्वं तस्य उदाहरणानि पुस्तके सन्ति। विष्णुं नत्वा इति उदाहरणमस्ति तत्र, वयं जानीमः। तत्र पश्यतु, एतानि उदाहरणानि दत्तानि सन्ति। इदानीं सद्य तु तस्य आवश्यकता नास्ति, वयं जानीमः। इदानीम् अत्र पश्यामः, पश्यतु, विष्णुं, अत्र तानि उदाहरणानि दत्तानि न सन्ति, अत्र पश्यामः। एतत् पश्यतु, विष्णुं नत्वा स्तौति इति अस्ति। तत्र नत्वा इति तत्र पूर्वकालक्रिया, स्तौति इति स्तुतिं करोति, विष्णुं नमस्कृत्य इति नत्वा स्तौति इत्यर्थः इति अस्ति तत्र। तर्हि तत्रापि एवमस्ति, नम इति धातुः अस्ति, नम धातुः अस्ति न, तत्र नम धातोः त्वा प्रत्ययः भवति। नम धातोः तत्र नमु प्रह्वत्वे शब्दे च, नम धातु प्रह्वत्वे शब्दे च, नम धातोः त्वा प्रत्ययः भवति। तत्र अनेन सूत्रेण अनुनासिकान्त प्रत्ययः धातुः अस्ति। अनुदात्तोपदेश वनति तनोत्यादीनाम् इति सूत्रेण
तत्र अनुनासिकस्य लोपः भवति। अनुनासिकस्य लोपः भवति चेत् तत्र एवं रूपं भवति, नत्वा नत्वा इति भवति। नत्वा इति भवति। एतदेकम् उदाहरणं नत्वा इत्यस्य तत्र अनुनासिकलोपस्य एकम् उदाहरणं तदस्ति। तदनन्तरं पुनः स्वरत्यादेः श्रुकः इति तत्रापि स्मारयति आचार्यः, स्वरत्यादेः श्रुकः इति नित्यम् इडभावः पूर्वविप्रतिषेधेन इति एकं पूर्वतनविषयः। तत्र पूर्वतनविषयस्य स्मारणम् अत्र चलति। तत्र सूत्रमस्ति श्रुकः इति सूत्रमस्ति। श्री इत्येतस्य उगन्तानां च किति प्रत्यये परतः इडागमः न भवति इति उक्तं तत्र। अर्थात् श्री इत्येतस्य पुनः उगन्तानां धातूनां च किति प्रत्यये परतः इडागमः न भवति। इडागम निषेधः कृतः अस्ति पूर्वम्। एतस्य सूत्रस्य स्मारणम् आचार्यः तत्र कृतवान्। अत्र नित्यम् इडभावः परतः इडागमः न भवति, स्वरति इत्यादेः इति उक्तं तत्र। तत्र केचन धातवः भवन्ति, तेभ्यः स्वर, सु, सु, धून्य अनन्तरम् ऊदित् धातवः। एतेषां विषये तत्र किं भवति, स्वरति सूति सूयति घूञुतितो वा इति यत्र विकल्पेन इट्टागमः भवति तस्य पूर्वविप्रतिषेधेन तत्र किं भवति, आचार्यः नित्यम् इट् निषेधः क्रियते। अयं विषयः पूर्वं चर्चितः विषयः। इदानीम् अहं पूर्णचर्चाम् अत्र न करिष्यामि। भवन्तः एतत् अवगच्छन्तु, अतः पुनः कालान्तरे कदाचित् वयं, कारणं तं पूर्णं प्रकरणम् इदानीं विवरणं कर्तुम् अस्माकं समयानुकूलता नास्ति। तेन कारणेन अहं केवलम् एतद् वदामि, अत्र श्रुकः किति इत्यनेन नित्यम् इडभावः भवति। आर्धधातुकस्य इड्वलादेः इति तत्र इडागमः भवितुमर्हति, तस्य निषेधः कृतः अस्ति पूर्वं। तस्य केवलं स्मरणं कारितवान् आचार्यः अत्र। तस्मात् किं भवति, श्रुत्वा, सूत्वा, धूत्वा इत्यादि रूपाणि भवन्ति। तस्य एवं तद् दर्शयामि अहं। यदा स्मृ धातु एकं पश्यामः अथवा सु धातुं पश्यामः, कोऽपि एकधातु स्वीकुर्मः चेत् पर्याप्तं। यदा स्मृ इति धातुं स्वीकुर्मः, स्मृ इति धातुं स्वीकुर्मः चेत् तत्र एकक्षणम्, पश्यतु, स्मृ इति धातुः अस्ति, एतदस्ति स्मृ इति धातु। तस्य अर्थः अस्ति शब्दोपतापयोः इति, स्वरति। तदेव तत्र सूत्रे तत्र स्वरति सूयति इति तत्र दत्तमस्ति। स्वरति इति एतत् स्मृ धातु, स्मृ धातोः त्वा इति प्रत्ययः भवति। त्वा भवति चेत् तस्य अनुबन्धलोपे त्वा इति भवति, स्मृ त्वा। स्मृत्वा इति स्थिते तत्र विकल्पेन इडागमः भवति। श्रुकः किति इति सूत्रेण आर्धधातुकस्य इड्वलादेः इति इट् भवति। प्रक्रियां केवलं वदामि, आर्धधातुकस्य इड्वलादेः इति तत्र इडागमः भवति। परन्तु श्रुकः किति इति सूत्रेण तस्य निषेधः भवति। तं बाधित्वा, तं निषेधं बाधित्वा स्वरति सूति सूयति घूञुतितो वा इति सूत्रेण तत्र विकल्पेन इडागमः भवति। तर्हि प्रथमम् आर्धधातुकस्य इड्वलादेः इति इडागमः, तस्य श्रुकः किति इति सूत्रेण निषेधः, तं निषेधं बाधित्वा किं भवति, स्वरति सूति यूति घूञुतितो वा इति सूत्रेण इडागमः भवति। परन्तु यदि विकल्पेन इडागमः तत्र भवितुम् अर्हति, परन्तु तत्र तथा नास्ति। पूर्वविप्रतिषेधेन
तत्र नित्यम् इट् निषेधः भवति इति एका चर्चा पूर्वं जाता अस्ति। तत्र पूर्वविप्रतिषेधः इति इत्युक्ते आर्धधातुकस्य इड्वलादेः इति इडुविधेः पूर्वमेव न इडुवशि कृति इति सूत्रेण इट् निषेधस्य आरम्भः अभवत् इति कृत्वा इट् निषेधारम्भ सामर्थ्यात् तत्र पूर्वविप्रतिषेधः इति कश्चन दीर्घः विषयः। भवन्तः एतावत् एतत् ज्ञानं तु अत्र इट् निषेधः भवति, अत्र इडागमः न भवति पूर्वविप्रतिषेधेन इति। तस्य किञ्चित् काचित् चर्चा अस्ति, इदानीं चर्चां न करिष्यामि। तर्हि नित्य इट् निषेधः भवति चेत् तत्र किं भवति? एवं भवति, श्रुत्वा इति रूपं भवति। एवं श्रुत्वा, सूत्वा, धूत्वा इत्यादि प्रयोगाः भवन्ति इत्यर्थः। तत्र एतावदेव तस्य सूत्रस्य विवरणम् अस्ति। एतावत् एतस्य सूत्रस्य विवरणं समाप्तम्। अत्र समानकर्तृकयोः पूर्वकाले इति तावत्पर्यन्तं तस्य चर्चा अस्ति। एतत् मया प्रतिपादितम्, अनन्तरं भवन्तः बालमनोरमां द्रष्टुं शक्नुवन्ति। अत्र अस्ति आर्धधातुकस्य इट् इत्यादेः इड् विधिकाण्डात् प्राक् नेड्वशिकृति इत्यादेः इण् निषेधकाण्डस्य आरम्भसामर्थ्यात् इह पूर्वविप्रतिषेधं, सामान्यतः परविप्रतिषेधः, विप्रतिषेधे परं कार्यम् इति भवति, परन्तु कुत्रचित् विशेषसन्दर्भे विप्रतिषेधे पूर्वं कार्यमपि भवति। अत्र पूर्वविप्रतिषेधः इति शुल्कः किति इति इट् निषेध एव प्रवर्तते इति भावः। तावदेव तस्य विवरणमस्ति। अग्रिमं सूत्रं त्वि स्कन्दिस्यन्दोः इति अग्रिमं सूत्रम्। त्वि स्कन्दिस्यन्दोः इति धातुद्वयं, स्कन्दधातु, स्यन्दधातु, एतयोः द्वयोः नकारस्य लोपः न भवति इति अस्ति। अत्र अनिदितां हल उपधायाः किङिति इति एकं सूत्रम्। एतत् पूर्वं चर्चितमस्ति अस्माभिः। अनिदिताम् इत्युक्ते धातोः नकारस्य लोपः भवति। किं भवति? अनिदितां हल उपधायाः किङिति इति सूत्रेण धातोः कित् प्रत्यये परे धातोः नकारस्य लोपः विधीयते। तत्र धातुं पश्यतु, एवमस्ति, स्कन्धधातु अस्ति। पश्यतु, स्कन्दति गतिशोषणयोः इति धातु, स्कन्दिर गतिशोषणयोः इति धातु। अत्र एवमस्ति, एतेन सूत्रेण एतत् सर्वं त्वा प्रत्यये परे सान्दर्भिकम् आनुषङ्गिकसूत्राणि, अर्थात् प्रकरणं भिन्नमस्ति, आनुषङ्गिकमस्ति एतत् सर्वम्। इदानीं त्वा प्रत्यये परे केषाञ्चन धातूनाम् इडागमः भवति, कुत्र इडागमः न भवति, कुत्रचित् नकारलोपः भवति, कुत्रचित् अनुनासिकलोपः भवति इति भिन्नभिन्नविषयाः भवन्ति। तान् विषयान् आचार्यः अत्र प्रतिपादयति। तत्र एतं प्रथमं सूत्रम्। तत्र पश्यतु, त्वा प्रत्यये परे स्कन्दधातोः स्यन्दधातोः उपधा नकारस्य लोपः न भवति। तर्हि उपधा नकारस्य लोपः न भवति इति चेत् प्रथमम् अस्माभिः किं वक्तव्यं भवति? उपधा नकारस्य लोपः केन सूत्रेण भवितुम् अर्हति, तत् प्रथमं द्रष्टव्यं। तदर्थमेव अहम् इदं सूत्रं दर्शितवान्, अनिदितां हल उपधायाः किङिति इति सूत्रं। तद् भवतां स्क्रीन् मध्ये पुरतः दृश्यते। अनिदितां हल उपधायाः किङिति इति सूत्रेण तत्र स्कन्द इत्यस्य नकारस्य लोपः भवितुम् अर्हति। नकारस्य लोपः भवितुम् अर्हति। तर्हि किं भवति? स्कन्द इत्यस्य नकारस्य लोपः भवितुम् अर्हति, तत्र निषेधः क्रियते अनेन सूत्रेण।
स्कंद इति भवति, त्वा इति भवति। तत्र एतद् भवितुम् अर्हति। किं भवितुम् अर्हति? नकारस्य लोपः भवितुम् अर्हति अनेन सूत्रेण, परन्तु तस्य लोपस्य निषेधः कृतः त्वि स्कन्दिस्यन्तोः इति सूत्रेण। तस्मात् किं भवति? स्कन्दत्वा इति भवति। स्कन्दत्वा इति स्थिते तत्र खरीचा इति सूत्रेण दकारस्य चर्त्वं भवति। दकारस्य चर्त्वं भवति चेत् एवं भवति। एवं भवति। पश्यतु, तत्र दकारस्य स्थानेपि तकारः भवति। स्कन्त्वा, स्कन्त्वा इति रूपं भवति। तदेव भवतां पुस्तके तत्र दत्तमस्ति। तत्र सन्त्वा इति प्रथमम् उदाहरणं तत्र दत्तमस्ति। एतत् पश्यतु, स्कन्त्वा इति उदाहरणम्। ऊदित्वात् इट्वा इति तत्र एवमस्ति। इडागम अत्रापि विषयः समानः, नकारस्य लोपः न भवति, परन्तु तत्र एकः विषयः अस्ति, तत्र इडागमः विकल्पेन भवति। अत्र विकल्पेन इडागमः भवति इति कृत्वा यदि इडागमः नास्ति चेत् स्यन्त्वा इति रूपं भवति, इडागमः भवति चेत् स्यन्दित्वा इति रूपं भवति। स्यन्द धातु, स्यन्दति इति भवन्तः धातुं जानन्ति। स्यन्द धातु भवति, विकल्पेन इडागमः भवति, तदनन्तरं त्वा भवति। तर्हि तत्र किं भवति? स्यन्ति त्वा इति एकं रूपं भवति। यदि इडागमः न भवति तर्हि स्यन् त्वा इति रूपं भवति। इति रूपद्वयं तत्र अस्ति। एतदेव एतस्य विवरणमस्ति। तावदेतस्य विवरणमस्ति। एतत् धातुद्वयोः एवं विवरणमस्ति। पश्यतु, अत्र त्रि स्कन्ति स्यन्तोः इति अस्ति। तदनन्तरम् आनुषङ्गिकम् अपरं सूत्रमस्ति, न त्वा सेट् इति अग्रिमं सूत्रम्। न त्वा सेट् प्रथमाध्यायस्य द्वितीयपादस्य सूत्रमस्ति एतत्। न त्वा सेट् इति अस्ति। न त्वा सेट्, पश्यतु, न इति अव्ययं, त्वा इति लुप्तविभक्तिकं प्रथमया विवरणमते, सेट् इति प्रथमा एकवचनम्। इटा सह वर्तते इति सेट्। इटा सह वर्तते इति सेट्। सेट् इत्युक्ते सार्थः, इटा सह वर्तते। अतिदेशसूत्रमस्ति, अर्थात् अत्र कित्वमस्ति। त्वा इति प्रत्ययः कित् प्रत्ययः, तस्य कित्वं नास्ति, अकित् इति चिन्तनीयम् इति अतिदेशः क्रियते। अतिदेशः भवति एतत्, अर्थात् त्वा इति कित् अस्ति, त्वा इति प्रत्ययः कित् प्रत्ययः, तं कित् इति न गणयामः इति अतिदेशः क्रियते। त्वा प्रत्ययः सेट् न कित् भवति, अर्थात् तत्र किं भवति? त्वा प्रत्ययः इट् सहितः त्वा प्रत्ययः, तं किद्वद्भावः न भवति। भवति चेत् गुणवृद्धिनिषेधः भवति। कित् नास्ति इति वदति चेत् तत्र गुणः वृद्धिः वा यत्किमपि भवति इत्यर्थः। किद्वद्भावनिषेधेन अकित्वकरणेन कः लाभः? तत्र गुणः भवति। सार्वधातुकार्धधातुकयोः इति गुणः भवति। यदि कित्वमस्ति किङिति च इति गुणनिषेधः भवति। अकित्वकरणेन तत् कित् नास्ति इति प्रतिपादनेन तत्र किं भवति? तत्र गुणः भवति। यदा पश्यतु, अहं दर्शयामि, तस्य उदाहरणं पश्यतु। यदा शयित्वा इति उदाहरणम् अस्ति। शयित्वा, तत्र स्पष्टं प्रसिद्धधातु शी धातु अस्ति। शी धातोः किं? शी धातोः समानकर्तृकयोः पूर्वकाले इति सूत्रेण त्वा प्रत्ययः अनुबन्धलोपः। शी त्वा इति अस्ति, अर्थात् एतत् कित् अस्ति इदानीम्, अर्थात् त्वा इति कित् अस्ति।
इदानीं तत्र इडागमः भवति सेट् अस्ति इति अत्र इडागमः भवति आर्धधातुकस्य इडवलातेः इति इडागमः भवति तर्हि शी इ अनन्तरं त्वा इति भवति पश्यतु इ इ त्वा इति भवति इदानीं सेट् त्वा अस्ति एतत् इदानीं सेट् त्वा अस्ति अर्थात् इट् सहित त्वा अस्ति वस्तुतः त्वा इति कित् अस्ति परन्तु अनेन सूत्रेण नक्त्वा सेट् इति सूत्रेण इदानीं पश्यतु इदानीं कित् अस्ति चेत् अत्र गुणः न भवति शी इत्यस्य किं भवति तत्र शी इत्वा इति तिष्ठति शी इत्वा इति इडागमः भवति चेत् एतेन सह भवति शी इत्वा इति भवति तर्हि अत्र समस्या का इत्युक्ते यदि त्वा इति कित् इति करोति चेत् शी इत्यस्य गुणः न भवति कथं किङ् इति च इति सूत्रेण निषेधः भवति तस्मात् अत्र सूत्रे किं कृतम् आचार्येण किं क्रियते अत्र त्वा इति प्रत्ययः कित् न यत् कित् अस्ति चेदपि तस्य अकिद्वद्भावः अतितिष्यते कित् इव न गणनीयम् अकित् इति गणनीयम् इत्यर्थः तर्हि किं भवति सार्वधातुकार्थधातुकयोः इति तत्र गुणः भवति शे इत्वा इति भवति शे इत्वा इति भवति तस्य अयादेशः भवति चेत् किं भवति शय इत्वा इति भवति मिलित्वा शयित्वा इति तत्र रूपं भवति शयित्वा इति तस्य लाभः एषः अस्ति शयित्वा इति भवति यत्र इट् सहितं भवति तत्रैव अयं नियमः भवति अन्यथा न भवति अन्यथा तत्र गुणः न भवति पश्यतु उदाहरणाय प्रत्युदाहरणं पश्यतु कृ धातोः त्वा प्रत्ययः अत्रापि अत्र इट् नास्ति अत्र इडागमः न भवति इति कृत्वा तत्र किं भवति इडागमः न भवति त्वा सेट् नास्ति एतत् कृ धातु तस्मात् त्वा भवति चेत् तत्र किं भवति अकित्वं नास्ति चेत् कित् अस्ति इति कृत्वा कृत्वा इत्येव रूपं भवति करित्वा इति रूपं तु न भवति अत्र इडागमः अस्ति चेदेव अयं विषयः भवति अन्यथा गुणः भवति चेत् करित्वा इति भवति अत्र गुणः नास्ति यत्र इट् सहितत्वा भवति तत्र तद् वयं जानीमः धातोः विवरणे अस्ति सेट् धातवः सन्ति नेट् धातवः सन्ति वेट् धातवः सन्ति तद् वयं यदा वयं तत्र पश्यामः तत्र दृश्यते न भवन्तः यदा कस्यचित् धातोः एतत् पश्यति तत्र पश्यतु इट् सहितमस्ति वा अनिट् अस्ति एतत् पश्यतु एतत् धातोः नियमः तत्र वयम् अवगन्तुं शक्नुमः एतावदस्ति एतस्य सूत्रस्य विवरणम् एतावत् सेट् त्वा कित् न स्यात् इदं प्रकरणं किञ्चित् अग्रे अनुवर्तते यदा त्वा प्रत्यये परे भिन्नभिन्नप्रकारस्य धातूनां भिन्नभिन्नप्रकारकविवरणानि भवन्ति नियमाः भवन्ति तत् प्रतिपादकानि सूत्राणि यदा एतदस्ति एतत् सर्वं बहूनि सूत्राणि सन्ति तत्र ऋषिं ऋषिकृषेः काश्यपस्य जृव्रश्चोः क्त्वी एतानि बहूनि सूत्राणि तदेव उदितो वा क्रमश्चक्त्वी जातनशां विभाषा एतत् सर्वं तिप्रत्ययपरस्य विषयः जहातेश्चक्त्वी समासे अनञ्पूर्वे क्तो लेप् एतदेव लेप् विधायकसूत्रमस्ति एवं तत्र एतं प्रकरणम् अग्रे अनुवर्तेत वयम् इदानीम् अद्य वयम् अत्र तिष्ठामः अग्रिमभागः श्वः शान्तिमन्त्रेण